श्रीरामदूत आञ्जनेय स्तोत्रम्। श्री रामदूत आंजनेय स्तोत्रम भगवान हनुमान जी की स्तुति में रचित एक अद्भुत और प्रभावशाली स्तोत्र है। इसमें हनुमान जी के दिव्य स्वरूप, उनकी शक्ति, भक्ति और श्री राम के प्रति उनकी निष्ठा का वर्णन किया गया है। यह स्तोत्र हनुमान जी के विभिन्न रूपों और उनके अद्वितीय गुणों का गायन करता है, जो साधकों को उनकी कृपा प्राप्त करने में सहायक है। हनुमान जी को संकट मोचन कहा गया है। इस स्तोत्र का पाठ करने से जीवन के सभी प्रकार के संकटों और बाधाओं का नाश होता है। इसका नियमित जप व्यक्ति को बल, साहस और मानसिक शांति प्रदान करता है। हनुमान जी की कृपा से असाध्य रोगों का नाश होता है और साधक को स्वास्थ्य लाभ मिलता है। यह स्तोत्र व्यक्ति में आत्मविश्वास और साहस को बढ़ाता है। पाठ करने से जीवन में सकारात्मकता और आध्यात्मिक ऊर्जा का प्रवाह होता है। हनुमान जी के प्रति भक्ति और समर्पण को बढ़ाने में सहायक है। यह स्तोत्र साधक को अदृश्य नकारात्मक शक्तियों और बुरी प्रवृत्तियों से बचाता है। श्री रामदूत आंजनेय स्तोत्रम का हर श्लोक भगवान हनुमान जी के अद्वितीय गुणों का विस्तार से वर्णन करता है। इसमें उनकी शक्ति, स्वरूप और उनके राम भक्ति के चरण रूप को व्यक्त किया गया है। इसका पाठ श्रद्धा और समर्पण भाव से करने पर हनुमान जी की कृपा से साधक के जीवन में सुख, शांति और समृद्धि आती है। हनुमान जी को प्रसन्न करने के लिए यह स्तोत्र अत्यंत प्रभावशाली और फलदायक है। इसे नित्य पाठ करना व्यक्ति को भगवान राम और हनुमान जी की भक्ति में स्थिरता और उन्नति प्रदान करता है। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं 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 सिद्धियोगं नतजनसदयम् आर्यपूज्यार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं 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 साक्षिभूतं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंसहंसं सकलदिशयशं रामदूतं नमामि। इति श्रीरामदूतस्तोत्रं सम्पूर्णम्।